जननीमब्दिसम्भवां श्रियं मुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलास्थितं पद्मालयं पद्मकरां पद्मपत्रानिवेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियेमहम् त्वं सिद्धस्त्वं स्वदा स्वाहा त्वं सुधालोकपावनि सन्ध्यारात्रिप्रभाभूति मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या उह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिपलदायिनी अन्वक्षकी त्रयीवार्ता दण्डनीतिस्त्वमेव च सौम्य जगद्रूपै त्वयैतदेवि पूरितम् कात्वा न्यात्मा मृते देवि सर्वयज्ञमयं वपु आधास्ते देव योगचिन्त्य गदभृता त्वया देवी ं सकलं भुवनत्रयं विनष्टप्रायमभ्यत्वा एदानीं समेधितं धारापुत्रस्तदागार सुहृद्यान्याधनादिकं भव्यते तन्महाभागे नित्यं त्वदीक्षणानृणाम् शरीरारोग्यमैश्वर्या परिपक्षय सुखं देवीत्वदृष्टिदृष्टानां पुरुषाणां न ना दुर्लभं त्वं माता सर्वलोकानां देवदेवो हरिपिता त्वयतद्विष्णुना चाम्बा जगद्व्याप्तं चराचरम् मा न कोशं तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च सर्वपावनी मा पुत्रान् मा सुहृद्वार्गान् मा पशुन् मा विभूषणं मम देवस्य विष्णोर्वक्षस्थलालये सत्त्वेन सौ च सत्याभ्यां तथा शीलादिविर्गुणैः त्यजन्ते तेन नराः सत्यं काये त्वया मले त्वयावलोकिताः सद्यः शीलादैः सकलैर्गुणैः धनैश्वर्यश्च युज्यन्ते पुरुषा निर्गुणा अपि श्लाघ्यस्य गुणीधनस्य कुलीनः स बुद्धिमान् सशुरश्च च विक्रान्तो यत्त्वं देवी निरीक्षसे सज्जो वैगुण्यमायन्ती शीलादा स कलागुणा पराजुकी जगद्दात्री यस्य वितं विष्णुवल्लभे न ते वर्णयितुं च गुणा जिह्वापि वेधसा प्रसीदद् देवि पद्माक्षी मास्मां साक्षीं कदाचन एवं त्रिसंस्तुता सम्यक् ग्राह्यादृश्या शतक्रतुं पश्यतां सर्वदेवानां सर्वभूतस्थिता द्विजा परिष्ठातुस्मि देवेश स्तोत्रेण ते हरे वरं वृणीशयस्तिष्ठो वरदाहं तव गता वरदा यदि मे देवी वारार्हो यदि चाप्यहं त्रैलोक्यं न त्वया त्याज्या मेषमेस्तु वरपरा स्तोत्रेण यस्त्वदैतेन त्वां स्तोष्यद्यभ्यसम्भवे सत्त्वया न परित्याज्यो द्वितीयोस्तु वरो मम त्रैलोक्यं त्रिदशश्रेष्ठ नः सन्त्यक्षामि वासना दत्तो यश्च सायं तथा पात्रस्तोत्रेण ने न मानवा मां स्तोष्यति न तस्याहं भविष्यामि परन्मुखी एवं ददौ वरौ देवी देवराजाय वै पुरा मात्रेय स्तोत्राराधनतोषिता मृगोख्यातं समुत्पन्न श्रीपूर्वमुददे पुनः देवताना यत्नेन प्रेषतामृतमन्धनी एवं यदा जगत्स्यामि देवदेवो जनार्धना अवतारं करित्येष तदा श्रीसत्सहायिनी नश्च पद्मसम्भूता ख्यादित्यो भूध्वदाहरी यदा च भार्गवो रामा तदा भूधारिणी राघवत्वे राघवत्त्वे भवत्सीत रुक्मिणी कृष्णजन्मनि अन्येषु चावतारेषु विष्णोरेपा नपायनी। देवे त्वे देवदेहेयं मनुष्यते च मानुषी विष्णुर्देहानुरूपां वै करोतेष्वात्मसन्ततं यस्त्वे चतृणया जन्मा लक्ष्यायश्च पटेन्नरा श्रिया न विद्युति तस्य गृहे यावत् कुलत्रयम् पच्यते येषु चैवीतेषा गृहेषु श्रीकथा मुनि आलक्ष्मी कलहाधारा न तेष्वास्ते कदाचना एतत् कथितं सर्वं जन्मापं परिपृच्छसि क्षीराब्दौ श्रीरधा जाता पूर्वं भृगुसुता सती नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं मुनीन्द्रपद्माक्षीं विष्णुवक्षस्तलास्थितं पद्मालयं पद्मकरां पद्मपत्रनिवेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियेमहम् त्वं सिद्धस्त्वं स्वदा स्वाहा त्वं सुधालोकपावनि सन्ध्यारात्रिप्रभाभूति मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या उह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिफलदायिनी अन्वक्षकी त्रयीवार्ता दण्डनीतिस्त्वमेव च सौम्य सौम्यै जगद्रूपै त्वयै पूरितं। पूरितम् देवी ज्ञात्वा वपु आधास्ते देवदेवे योगचिन्त्य त्वया देवी ं सकलं भुवनत्रयं विनष्टप्रायमभ्यत्वा एदानीं समेधितं धारापुत्रास्तदागार सुहृदान्याधनाधिकं भव्यते तन्महाभागे नित्यं नृणाम् शरीरारोग्यमैश्वर्या परिपक्षयसुखं देवीत्वदृष्टिदृष्टानां पुरुषाणां न ना दुर्लभं त्वं माता सर्वलोकानां देवदेवो हरिपिता त्वयतद्विष्णुना चाम्बा जगद्व्याप्तं चराचरम् मा न कोशं तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च यजदे सर्वपावनी मा पुत्रान् मा सुहृद्मार्गान् मा पशून् मा विभूषणं मम देवस्य विष्णोर्वक्षस्थलालये सत्त्वेन सौ च सत्याभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नरास्त सत्यं ताये त्वया मले त्वयावलोकिता सद्यः शीलादैः सकलैर्गुणैः धनैश्वर्यश्च युज्यन्ते पुरुषा निर्गुणा अपि श्लाघ्यस्य गुणीधनस्य कुलीनः स बुद्धिमान् ससुरश्च विक्रान्तो यत्त्वं देवी निरीक्षसे सज्जो वैगुण्यमायन्ती शीलादा स कला गुणा जगद्दात्री यस्य वितं विष्णुवल्लभे न ते वन्यितुं गुणादिह्वापि वेधसा प्रसीदद्देवि पद्माक्षी मास्मां साक्षीं कदाचन एवं श्रिस्संस्तुता सम्यक् ग्राह्या दृश्या शतक्रतुं पश्यतां सर्वदेवानां सर्वभूतस्थिता द्विजा परिष्ठातुस्मि देवेशा स्तोत्रेण ते हरे वरं वरदाहं तव गता वरदा यदि मे देवी वारार्हो यदि चाप्यहं त्रैलोक्यं न त्वया मेषमेस्तु वरपरा स्तोत्रेण यस्त्वदैतेन त्वां स्तोष्यद्यभि सम्भवे सत्त्वया परित्याज्यो द्वितीयोस्तु वरो मम त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्षामि वासना दत्तो वरमयायन्ते स्तोत्राधनतुष्टया यश्च सायं तथा पात्रस्तोत्रेण ने न मानवा मां स्तोष्यति न तस्याहं भविष्यामि परन्मुखी एवं ददौ वरौ देवी देवराजाय वै पुरा मात्रेय भृगोख्यातं समुत्पन्न श्रीपूर्वमुददे पुनः देवताना यत्नेन प्रेषतामृतमन्धनी एवं यदा जगत्स्यामि देवदेवो जनाधना अवतारं करित्येष तदा श्रीसत्सहायिनी पुनश्च पद्मसम्भूता ख्यादिच्यो भूध्वदाहरी यदा च भार्गवो रामा तदा भूधारिणी द्वियं राघवत्वे भवत्सीत रुक्मिणी कृष्णजन्मनि अन्येषु चावतारेषु विष्णो रेपानपायिनी देवे त्वे देवदेहेयं मनुष्यते च मानुषी विष्णुर्देहानुरूपां वै करोतेष्मात्मसन्ततं यस्त्वे चतृणया जन्मा लक्ष्यायश्च पटेन्नरा श्रिया न विद्युत् तस्य गृहे यावत् कुलत्रयम् पच्यते येषु चैवेतेषा गृहेषु श्रीकथा मुनि आलक्ष्मीकलहाधारा न तेष्ट्वास्ते कदाचन एतत् ते कथितं सर्वं जन्मापं परिपृच्छसि क्षीराब्दौ जाता पूर्वं भृगुसुता सती सर्वलोकानां जननीमब्धिसम्भवां श्रियं मुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलास्थितं पद्मालयं पद्मकरां पद्मपत्रनिवेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियेमहम् त्वं सिद्धस्त्वं स्वदा स्वाहा त्वं सुधालोकपावनि सन्ध्यारात्रिप्रभाभूति मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या उप्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिपलदायिनी अन्वक्षकी त्रयीवार्त दण्डनीतिस्त्वमेव च सौम्य सौम्यै जगद्रूपै त्वयैतदेवी पूरितं। पूरितम् कात्वा ज्ञात्वा मृते देवि सर्वयज्ञमयं वपु आधास्ते देव देवे स्या योगचिन्त्य गदभृता त्वया देवी परित्यक् सकलं भुवनत्रयं विनष्टप्रायमभ्यत्वा एदानीं समेधितं धारापुत्रास्तदागार सुहृद्यान्याधनादिकं भव्यते तन्महाभागे नित्यं नृणाम् शरीरारोग्यमैश्वर्या परिपक्षयसुखं देवीत्वदृष्टिदृष्टानां पुरुषाणां न ना दुर्लभं त्वं माता सर्वलोकानां देवदेवो हरिपिता त्वयतद्विष्णुना चाम्बा जगद्व्याप्तं चराचरम् मा न कोशं तथा गोष्ठं मा गृहं मा मा शरीरं कलत्रं च सर्वपावनी मा पुत्रान् मा सुहृद्मार्गान् मा पशून् मा विभूषणं मम देवस्य विष्णोर्वक्षस्थलालये सत्त्वेन सौ सत्याभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नरास्त सत्यं काये त्वया मले त्वयावलोकिता शीलादैः सकलैर्गुणैः धनैश्वर्यश्च युज्यन्ते पुरुषा निर्गुणा श्लाघ्यस्य गुणीधनस्य कुलीनः स बुद्धिमान् ससुरश्च विक्रान्तो यत्त्वं देवी निरीक्षसे सज्जो वैगुण्यमायन्ती शीलादा स कलागुणा पराज्मुकी जगद्दात्री यस्य वितं विष्णुवल्लभे न ते वर्णयितुं च गुणानिह्वापि वेधसा प्रसीदद् देवि पद्माक्षी मास्मां साक्षीं कदाचन एवं श्रीसंस्तुता सम्यक् क्राह्या दृश्या शतक्रतुं पश्यतां सर्वदेवानां सर्वभूतस्थिता द्विजा परिष्ठातुस्मि देवेशा स्तोत्रेण नेन ते हरे वरं वरदाहं तव गता वरदा यदि मे देवी वारार्हो यदि चाप्यहं त्रैलोक्यं न त्वया मेषमेस्तु वरपरा स्तोत्रेण यस्त्वदैतेन त्वां स्तोष्यत्यभि सम्भवे सत्त्वया न परित्याज्यो द्वितीयोस्तु वरो मम त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्षामि वासना दत्तो वरमयायन्ते स्तोत्राधनतुष्टया यश्च सायं तथा पात्रस्तोत्रेण ने न मानवा मां स्तोष्यति न तस्याहं भविष्यामि परन्मुखी एवं ददौ वरौ देवी देवराजाय वै पुरा मात्रेय स्तोत्राराधनतोषिता भृगोख्यातं समुत्पन्न श्रीपूर्वमुददे पुनः देवताना यत्नेन प्रेषतामृतमन्धनी एवं यदा जगच्छ्यामि देवदेवो जनार्दना अवतारं करित्येष तदा श्रीसत्सहायिनी पुनश्च पद्मसम्भूता ख्यादिच्यो भूध्वदाहरी यदा च भार्गवो रामा तदा भूधारिणी द्वियं राघवत्वे भवत्सीत रुक्मिणी कृष्णजन्मनि अन्येषु चावतारेषु विष्णोरेपा नपायिनी देवे त्वे देवदेहेयं मनुष्यते च मानुषी विष्णुर्देहानुरूपां वै करोतेष्मात्मसन्ततं यस्त्वे च तृणया जन्मा लक्ष्यायश्च पटेन्नदा श्रिया न तस्य गृहे यावत् कुलत्रयम् पच्यते येषु चैवतेषा गृहेषु श्रीकथा मुनि आलक्ष्मी कलहाधारा न तेष्ट्वास्ते कदाचना ये कथितं सर्वं जन्मापं परिपृष्टसि क्षीराब्दौ जाता पूर्वं भृगुसुता सती इति श्री इन्द्रकृतलक्ष्मीस्तोत्रं सम्पूर्णम्